नमः नारायण अखिल गुरु भगवन् नमस्ते सच्चिदानंद रूपाय विश्वोत्पत्यादि हेतवे तापत्रय विनाशाय श्री कृष्णाय वयम् नमः राजोवाच यया भुक्त सहस्राक्षः सवाहान् रिपुसैनिकान् क्रीडन्निव विनिर्जित्य त्रिलोक्या भुभुजे श्रियम् भगवन् सन्ममाख्याहि वर्म नारायणात्मकम् यता तदा शत्रु येन गुप्तो जयं हृदे श्रीशुक उवाच बृहत् पुरोहितस्त्वाष्ट्रः महेन्द्रायानुपृच्छते नारायणाख्यं वर्माः तदिहैकमनाशृणु विश्वरूप उवाच दौताङ्घ्रिपाणिराचम्य सपवित्र उदन्मुखः कृतस्वाङ्गकरन्यासः मन्त्राभ्यां वा कृतशुचिः नारायणमयं वर्म सन्नहे भय आगते पादयोजानुरोरुर्वोः उदरे हृदयथोरसि मुखे शिरस्यानुपूर्वात् ओङ्कारादीनि विन्यसे ॐ नमो नारायणायेति विपर्ययमहापि मा करण्यासं ततः कुर्यात् द्वादशाक्षरविद्यया प्रणमादि यकारान्तम् अङ्गुल्यङ्गुश्च पर्वसु न्यसे हृदय ओङ्कारम् विकारमनुमूर्धनि षकारं तु भ्रुवोर्मध्ये नकारं शिखया दिशे वेकारं नेत्रयोर्युञ्च नकारं सर्वसन्धिषु मकारमस्त्रमुद्दिश्य मन्त्रमूर्तिर्भवेद्बुधः सविसर्गं हणन्तं तत् सर्वदिक्षु विनिर्दिशेत् ॐ विष्णवे नमः इति आत्मानं परमं ध्यायेत् ध्येयं षट्शक्तिभिर्युतं विद्यातेजस्तपो मूर्तिम् इमं मन्त्रमुदाहरेत् ॐ हरिर्विद्यां मम सर्वरक्षां न्यस्ताम्रिवद्म पटवेन्द्रपृष्ठे दरानि चर्मासि गदेषु चाप पाशां दधानोश्च गुणोश्च बाहुः जयेषु मां रक्षतु मत्स्यमूर्तिः यतो गणेभ्यो वरुणस्य पाशात् सर्वेषु माया वडुवा मनोव्यात् त्रिविक्रमख्ये बहु विश्वरूपः दुर्गेष्वटव्याजिमुखादिषु प्रभुः पायाणसिंहो सुरयूथपारिः विमुञ्चतो यस्य महाटहासं दिशो विने दुर्यपदंश्च गर्भाः रक्षत्वसौ माध्वनि यज्ञकल्पः स्वनश्चयो नियतधरोवराहः रामो द्रिकूटेश्वत विप्रवासे सलक्ष्मणो व्याद्भरताग्रजोऽस्मात् मामुग्रधर्मादखिलाक्रमादात् नारायण पातु नरश्च हासात् धृतस्वयोगादयोगनाथः पायाद्गुणेश कपिलकर्मबन्धात् सनत्कुमारो वतु कामदेवा हयशीर्षा मां पतिदेव हेलना देवर्षिवर्यः पुरुषार्चनान्तरात् ऊर्मो हरिर्मां निरयादशेषात् द्वन्द्वन्तरिर्भगवान् पात्वपत्यात् द्वन्द्वाद्वयादृशभो निर्
चिदात्मा यज्ञश्च लोकादवता जनाता बालो गणा क्रोधवशादहीन्द्रः द्वैपायनो भगवान् प्रबोधात् बुद्धस्तु पाखण्डगणात् प्रमादात् कलि कले कालमलात् प्रपातु धर्मामनायोरुभृतावतारः मा केशवो हृदया प्रादरव्या गोविन्द आसङ्गमवात्मवेणुः नारायण प्राह्णमुदात्त शक्तिः मध्यान्निले विष्णुररीन्द्रपाणिः देवो पराह्णे मधुवो ग्रदन्वा सायं त्रिधामाधुमाधवो मां दोषे ऋषिकेश उदात्तरात्रे निशीतलेको मधुपद्मनाभः श्रीवत्सदा मा परकात्र ईशः प्रत्युष ईशो सिदरो जनार्दनः दामोदरो व्यादनुसन्ध्यं प्रभाते विश्वेश्वरो भगवान् कालमूर्तिः चक्रं युगं तामति विद्महे ब्रह्मसमन्ता भगवत्प्रयुक्तम् दन्तग्निदन्तस्थिरसैन्यमाशु कक्षं यथा वात सखो बुदाशः गदेशने स्पर्शन विस्फुलिङ्गे निष्पिण्डि निष्पिण्ड्यजितप्रियासि कूष्माण्डवैनायक यक्षरक्षो भूतग्रहां शूर्णय चूर्णयारी त्वं यादुदानप्रमदप्रेतमात्र पिशाच विप्रग्रहगोरदृष्टि दरेन्द्र विद्रामय कृष्णपूरितः भीमस्वनोरेण हृदयानि कम्पयन् त्वं दिग्मदाराशिवरारिसैन्यम् ईश प्रयुक्तो मम चिन्दि चिन्दि चक्षुंषि चर्मच्छदचन्द्रचादय विषामघोनां भरपापचक्षुषाम् यन्नो भयं गृहेभ्यो भूत् केतुभ्यो नृभ्य एव च सरीसृपेभ्यो दंष्टेभ्यः भूतेभ्यो भोग्य एव सर्वाण्येतानि भगवन् नामरूपास्त्रकीर्तनात् प्रयातु संशयं सद्यः येन श्रेयप्रदीपकाः गरुडो भगवान् स्तोत्र स्तोतच्छन्दोमयः प्रभुः रक्षत्वशेषकृच्छेभ्यः विश्वक्सेन स्वनामभिः सर्वाभ्यो हरे नाम रूपयानायुतानि नः बुद्धीन्द्रियमनः प्राणान् पाण्डुपार्षदभूषणाः यथा हि भगवानेव वस्तुतः सदसच्चयत् सत्येनायेन नः सर्वे यान्तु नाशं भद्रवाः यदैकात्म्यानुभावानां विकल्परहितः स्वयं भूषणायुधलिङ्गाख्या प्रत्ये शक्तिस्वमायया तेनैव सत्यमानेन सर्वज्ञो भगवान् हरिः पातु सर्वैः स्वरूपेण सदा सर्वत्र सर्वगः विदिक्षु दिक्षु द्रुमधः समन्ता अन्तर्बहिर्भगवान्नारसिंहः प्रमापयन् लोकभयं स्वनेन स्वतेजसा ह्रस्तसमस्ततेजाः मघवन्निरमाख्यातम् नारायणात्मकम् विजेशस्य सायेन दंशितो सूरयूतपान् एतद्धारयमाणस्तु यं यं पश्यति चक्षुषा पदासंस्पृशे सद्यः सा प्रसा समुच्यते न कुतश्चित् वयं तस्य
विद्यां भारयतो भवेत् राजसस्य ग्रहादिभ्यः व्याघ्रादिभ्यश्च कर्हिचित् इमां विद्यां पुरा कश्चित् कौशिको धारयन् द्विजः योगधारणया स्वाङ्गम् जहौ समुद्धन्वनि तस्योपरि विमानेन गन्धर्वप्रतिरेकदा ययौ चित्रयतश्रीभिः वृतो यत्र द्विचक्षयः गगन्मान्यपदः सद्यः स विमानो व्यपाक्षिराः सर्वागणवीर्यवचनात् आसीन्नादाय विस्मितः प्रास्य प्राची सरस्वत्याम् स्नात्वा धामस्वमन्मतात् श्रीशुक उवाच यदं शृणुयात् काले यो धारयति चाकृतः तं नमस्यन्ति भूतानि मुच्यते सर्वतो भयात् एतां विद्यामतिगतः विश्वरूपाच चक्रतुः त्रैलोक्यलक्ष्मी भुभुजे विनिर्जित्य हृदे सुरान् न भोग्यवस्तूनि न नागपृष्टम् न सिद्धिलाभम् परमीशकांक्षे प्रसन्नमन्दस्मितसुन्दरं ते मुखाम्बुजं दर्शय सन्ततं मे